अथ श्रीसोमसुन्दराष्टकम्। इन्द्र उवाच एकं ब्रह्मा द्वितीयं च परिपूर्णं परापरम् इति यो गीयते वेद्यैस्तं वन्दे सोमसुन्दरम्। ज्ञातृज्ञानज्ञेयरूपं विश्वव्याप्यं व्यवस्थितं यं सर्वैरप्यदृश्यो तं वन्दे सोमसुन्दरम्। अश्वमेधादियज्ञैश्च यः समाराध्यते द्विजैः ददाति च फलं तेषां तं वन्दे सोमसुन्दरम्। यं विदित्वा बुधाः सर्वे कर्मबन्धविवर्जिताः लभन्ते परमां मुक्तिं तं वन्दे सोमसुन्दरम्। देवदेवं यमाराध्य मृकण्डूतनयो मुनिः नित्यत्वमगमत्सद्यस्तं वन्दे सोमसुन्दरम्। निजनेत्राम्बुजकृतं पूजया परितोषयं श्रीपतिर्लभते चक्रं तं वन्दे सोमसुन्दरम्। येन सर्वं जगत्सृष्टं रक्षितं संहृतं क्रमात् न त्वं विज्ञानमानन्दं तं वन्दे सोमसुन्दरम्। यस्मात् परं चापरं च किञ्चिद्वस्तु न विद्यते ईश्वरं सर्वभूतानां तं वन्दे सोमसुन्दरम्। यस्मै वेदाश्च चत्वारो नमस्यन्त वपुर्धराः ईशानं सर्वविद्यानां तं वन्दे सोमसुन्दरम्। यस्य प्रमाणमात्रेण सन्ति सर्वाश्च सम्पदः सर्वसिद्धिप्रदं शम्भुं तं वन्दे सोमसुन्दरम्। यस्य दर्शनमात्रेण ब्रह्महत्यादिपातकम् अवश्यं नश्यति क्षिप्रं तं वन्दे सोमसुन्दरम्। उत्तमाङ्गञ्च चरणं ब्रह्मणा विष्णुनापि च न दृश्यते यस्य यत्नस्तं वन्दे सोमसुन्दरम्।